मन्यः मङ्गलाचरणं कुर्मः। ॐ विश्वानि देवसवितर्तुरितानि करासुव यद्भद्रं तन्ननासुव यस्य ज्ञानदया सिन्धोरगाधस्यानघा गुणाः सेव्यतामक्षयो धीरा सश्रिये चामृताय च। नमः सर्वेभ्यः भवद्भ्यः श्रोतृभ्यः। अस्माभिः गते पाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयम् अमरकोशः इत्याख्यस्य कोशग्रन्थस्य तत्र प्रथमकाण्डस्य स्वर्गवर्गं पठन्तः स्मः। अस्माकं क्रमे अस्य स्वर्गवर्गस्य एकविंशः पाठः गतपाठः प्रवृत्तः अभूत्। तत्र कृष्णस्य पितुः नामद्वयं, ततः पूर्वम् ऊनत्रिंशन्नामानि यानि विष्णोः पठितानि तेषु विश्वम्भरः कैटभजित् विधुः श्रीवत्सलाञ्छनः इति एकं तत्र एका पङ्क्तिः एषा पठिता। ततः परं कृष्णपितुः द्वे नामनि अपि अस्माभिः पठितानि। वसुदेवोऽस्य जनकः स एव आनकदुन्दुभिः इति। आ, ततः परं भवतां प्रश्नोत्तरसमाधानं तत्र कृतम्। अद्य वयम् अग्रिमं श्लोकं पठामः। तत्र 17 नामानि बलभद्रस्य अग्रिमश्लोकद्वये भवति। तत्रापि प्रथमं श्लोकं नाम द्वयोः मध्ये यः प्रथमः श्लोकः तम् अद्य वयं पठिष्यामः। एवञ्च स्वर्गवर्गस्यास्य द्वाविंशस्य पाठस्य आरम्भः अस्माकं क्रमे भवति। अ, पाठारम्भः अद्यतनपर्वणः शुभकामना प्रदानपूर्वकं क्रियते। रामनवमीपर्वणः सर्वेभ्यः शुभकामना। श्लोकम् एकवारं वदामः। बलभद्रः प्रलम्बघ्नो बलदेवोच्युताग्रजः रेवतीरमणो रामः कामपालो हलायुधः इति। अत्र बलभद्रादयः बलभद्रादीनि यानि नामानि तानि एकवारं पश्यामः। क्षणमेकम्। तर्हि बलभद्रः इति प्रथमं नाम श्रीकृष्णस्य अग्रजस्य इतिहासे प्रसिद्धः बलरामः, तस्य प्रथमं नाम अत्र परिगणितं बलभद्रः इति। बलं भद्रं नाम श्रेष्ठम् अस्य इति बलभद्रः। एवमपि तत्र विग्रहः क्रियते। किञ्च तत्र बलेन भद्रः इत्यपि अस्ति विग्रहः कश्चन। स्वकीयेन बलेन तत्र तस्य भद्रतायां बलं करणं भवति। अतः तेन बलेन सह भद्रत्वं प्राप्नोति। भद्रशब्दस्तु रक् औणादिके रक् प्रत्यये कृते सिद्ध्यति इति। रन् रन् प्रत्यये कृते सिद्ध्यति। भदीति धातोः रन् प्रत्ययः निपात्यते औणादिषु। अतः बलं भद्र। बल इति धातुरपि अस्ति। बहुषु अर्थेषु बल इति धातुः धातुपाठे प्रयुक्तः दृश्यते। अतः तस्मात् बल इति धातोः अच् इत्यादि प्रत्ययं कृत्वा
तत्र बलशब्दः सिद्धः भवति। बलजीवने बलप्राणने बलार्थे एतादृशेषु अर्थेषु एषः धातुः भवति। बलं बहूनां सविधे भवति, परन्तु सर्वेषां बलं श्रेष्ठं भवितुम् अर्हति इति नास्ति। रावणस्य सविधे अपि बलमासीत्, त्रिलोकस्य विजेता रावणः, परन्तु तस्य बलं श्रेष्ठं नासीत्, दुष्टमासीत्, अन्येषाम् उत्पीडनाय आसीत्। अस्तु। ततः प्रलम्बघ्नः इति अस्ति। अस्य निर्वचनं क्रियते, पश्यन्तु। प्रलम्बं हतवान्। हम्म। प्रलम्बाख्यः कश्चन प्राणी तस्य हननं कृतवान्, अतः एषः तत्र प्रलम्बघ्नः भवति। दैत्यभेदः भवति। कश्चन दैत्यः आसीत् प्रलम्बासुरः, तस्य हननम् एषः कृतवान्। तर्हि अत्र प्रलम्ब इति उपपदे सति प्रलम्ब इत्यत्रापि प्र इति उपसर्गः अ, लम्ब इति धातुरेव भवति। तस्मात् अच् प्रत्ययं कृत्वा प्रलम्बते इति प्रलम्बः, तं प्रलम्बं हतवान्। तर्हि प्रलम्ब इति कर्मण्युपपदे सति हन् धातो हति, क्षन्तव्यं, हन् गति हिंसार्थ्योः, हन् गति हिंसयोः, हा, हिंसार्थे अपि भवति गत्यर्थकोऽपि भवति हन् धातुः। अतः प्रलम्ब इति उपपदे सति हन् धातोः मूलविभुजादिभ्यः अनेन वार्तिकेन कप् प्रत्ययः भवति। मूलविभुजादित्वात् कः, कप् प्रत्ययः भवति। प्रलम्ब हन् क, क एतस्य अकारः विशिष्यते, ककारस्य इतसंज्ञा भवति। प्रलम्ब हन् अ, ततः अत्र उपधालोपः भवति। हन् इत्यत्र हकारात् परतः यः अकारः अस्ति तस्य लोपः भवति। गमः न जनखन घसां लोपः क्त्यनङि इति स्मरन्नस्मि, एकवारं पश्यामः। सूत्रपाठः गमः हन्, हन् धातु तत्र पठितः अस्ति खलु। हन जनखन घसां, प्रायः अनेनैव कोऽर्थः। गम हन जन खन इत्येतेषु अङ्गानाम् उपधाय एवमेव उपधायाः लोपः भवति। अजादौ वृत्ते नित्यनै वरतः, आम्, कप् प्रत्ययः कित् अस्ति एव खलु, अतः परतः अतः भवति। तर्हि का स्थितिः जाता? प्रलम्ब हन्, हन्, हन् इत्यत्र हकारोत्तरवर्तिनः अकारस्य लोपः खलु कृतः। प्रलम्ब ह न आ इति स्थिते ततः परम् एकं सूत्रं भवति हकारस्य घकारादेशं कर्तुम्, अत्र नास्ति, तदस्माभिः अष्टाध्याय्याम् अवलोक्यते चेत् ज्ञायते। हो हन्तेर्णेषु इति किञ्चन सूत्रं, तेन सूत्रेण हकारस्य कुत्वं क्रियते, अर्थात् घकारादेशः क्रियते। प्रलम्ब घ् न, प्रलम्बघ्न प्रलम्बघ्न, कृतघ्न इत्यादीनि रूपाणि साध्यन्ते खलु, तद्वत् अत्र प्रलम्बघ्नः इति। सम्यक्। इदमपि एकं विशेषणं भवति बलरामस्य। अग्रिमं विशेषणं बलदेवः इति। बलेन दीव्यति, बलशब्दस्य व्युत्पत्तिः उक्ता एव। बलेन दीव्यति इति विग्रहे बल इति उपपदात् दिव् क्रीडादिषु अर्थेषु अस्ति खलु धातु, दिवादिगणस्य प्रथम एव धातु, तस्मात् अच् प्रत्ययः नन्दिग्रहि पचादिभ्यो ल्युणिन्यचः इत्यनेन। अतः बल दिव आ उपधा गुणः भवति। बल देव बलदेव, तथा विभक्तिकार्ये कृते बलदेवः इति प्रयोगः अत्र सिद्धः भवति। समीचीनम्। एतदपि जातम्। अग्रे किमस्ति पश्यन्तु। अच्युताग्रजः इति।
कथम अत्र षष्ठीसमासपरतया विग्रहः उक्तः अच्युतस्य अग्रजः इति। सम्यक्। अच्युतशब्दस्य चर्चा विष्णुनामसु जाता इति स्मरामि। च्युतिर् इति धातोः कर्मणि क्तप्रत्ययः। कर्तरि क्तप्रत्ययोऽपि भवितुमर्हति। अथवा आदौ कर्मणि क्तप्रत्ययः च्युतं साधनीयं खलु। अविद्यमानं च्युतं यस्य सः अच्युतः। च्युतशब्दः क्तान्तः आदौ साधनीयः, ततः बहुव्रीहिसमासः करणीयः। नयोस्त्यर्थानां वाच्यो वाच्योत्तरपदलोपः अच्युतः यथा अपुत्रः तद्वत् अच्युतः। परन्तु अत्र तु किमस्ति अच्युतः अच्युतस्य अग्रजः इति अस्ति। अच्युतशब्दः सिद्धः, तर्हि अच्युतस्य अग्रजः भवति। अच्युतः कः? स्वयं श्रीकृष्णः। अग्रे जातः अग्रजः भवति नाम अस्माकम् अपेक्षया यः पूर्वं जातः जन्म प्राप्तवान् भवति सः अग्रजः भवति। औणादिकसूत्रद्वारा एषः शब्दः निपात्यते। कः? अग्र इति शब्दः। ऋज्रेन्द्र इत्यादि सूत्रमस्ति, सुदीर्घं सूत्रं, तत्र निपात्यते। तर्हि एवम् अच्युतस्य अग्रजः भवति एषः। कः? बलरामः। अग्रिमं पश्यन्तु। रेवतीरमणः अपि अस्ति सः। रेवत्याः रमणः इति विग्रहः क्रियते। नन्दित्वात् नन्द्यादित्वात् लिहु नाम रेवती इति तस्य पत्न्याः नाम। तस्याः एषः रमणः भवति। रेवतस्य पुत्री रेवती इति श्रूयते। तत्र व्युत्पत्तिः दृश्यते। रेवतशब्दात् अण् प्रत्ययः प्रत्यार्थकः, ततः रेवती इति शब्दः साध्यमानः दृश्यते। अणु न स्यात्, अतः रेवतस्य पुत्री इति पुंयोगादाख्यायाम् इत्यनेन ङीषि ङीपि ङीषि सति रेवती इति शब्दः साधनीयः स्यात्। अन्यथा रैवती इति स्यात् खलु यदि अण् स्यात्। अतः तद्धितान्तता तु न युज्यते। तस्याः एषः रमणः वर्तते। अपि च तदेव अत्र नाम रम् धातोः ल्युप् प्रत्ययः वक्तव्यः। रमो उपरमे एवं भवति खलु। अतः रेवती आ, रेवती इति पृथक् पदमस्ति। रमणः कथं साधितः अस्ति? रम् धातोः नन्दिगृहीपचादिभ्यः ल्युणिन्य च इत्यनेन ल्यु इति प्रत्ययं कृत्वा एतत् साधितम् अस्ति। ल्यु एतस्य यु अवशिष्यते। रेवती यु अनादेश। रेवती अन क्षन्तव्य। रम ल्यु रम यु युवरणाको रम अन रमण अट्कुमाङ्गं व्यवायेऽपि तेनत्वं रमण विभक्तिकार्यके रमण तत्र रमणः इति सिद्ध्यति। ततः षष्ठीसमासः करणीयः। रेवत्याः रमण इति तावदेव। रामः इति अपि बलरामस्य एकं नाम वर्तते। केवलं रामः इत्यपि वदामः। तत्र तु पश्यन्तु रमते नाम यः रमणं करोति सः रामः। ज्वलितिगसन्तेभ्यो णः इति णः इत्यनेन प्रत्ययो भवति। तस्य अवशिष्यते उपधा दीर्घः भवति राम अथवा रमन्ते अस्मिन् योगिनः इति वा इत्यपि उच्यते। यस्मिन् योगिनः रमन्ते, यस्मिन् योगिनः रमणं कुर्वन्ति सोऽपि रामः भवति इति। एवं खलु। तथा चेत् रमन्ते अस्मिन् योगिनः इति व्युत्पत्तिश्चेत् तर्हि हलश्चैत्यनेन घञ् भवति। अतः रामः इति रूपं सिद्धं भवति। पुनश्च कामपालः इत्यपि तस्य नाम एकं भवति। कामान् पालयति। कामाः नाम इच्छाः। इच्छानां पालनं नाम रक्षणं करोति।
तत्रत्याः व्रजवासिनः अथवा दुष्टपीडिताः केऽपि सज्जनाः तेषाम् इच्छा भवति दुष्टैः निवृत्तिः दुष्टेभ्यः निवृत्तिं प्राप्नुयाम इति तर्हि तेषां कामान् पालयति रक्षति अतः कामपालः भवति कमु धातोः घञ् प्रत्यये कामशब्दः सिद्धः भवति इत्यपि अस्ति तर्हि प्रकृते हा हा कामान् पालयति पालरक्षणे इति धातोः कर्मण्यण इति प्रत्ययः भवति कामपाल अण अ कामपालः इत्यपि तस्य नाम अस्ति हलायुधः इति हम्म? अत्र पश्यन्तु हलम् आयुधं यस्य कृषिक्षेत्रे कर्षणार्थं हलं भवति खलु तद् हलं गृहीत्वा तेनैव प्रहरति स्म कोऽपि पुरतः आगतः चेत् हलम् उत्थाप्य साक्षात् ताडनमेव एतादृशः हलायुधः तर्हि हल् धातोः अच् प्रत्ययः हलशब्दः सिद्धः भवति आङ् उपसर्गपूर्वकः युध धातुः भवति तस्मात् कप् प्रत्ययं कृत्वा इगुपदः अस्ति इगुपदज्ञा प्रीकिरः कः कप् प्रत्ययं कृत्वा आयुधशब्दः सिद्धः भवति आयुधं नाम शस्त्रं हलायुधः सः अस्ति इति भावः समीचीनम् इति त्रयोविंशस्य श्लोकस्य शब्दानाम् अत्र विषये उक्तम् समीचीनम् अधुना अ, केचन प्रश्नाः आगताः सन्ति तेषां प्रश्नानां अ, किञ्चित् चिन्तनं करोमि रजनीश महोदय अत्र अस्ति आं महोदय नमस्ते। अस्तु अस्तु भवतः प्रथमः प्रश्नः तत्र समूहे सूत्रपाठे वृजिधारि सहितपि अपि च अन्यत्र इक् प्रत्ययेन सह धातवः निर्दिष्टाः सन्ति छान्दसः मर्यादाकृते एव वा अथवा विशिष्टं प्रयोजनं भवितुमर्हति यतः ष्टिपः यङ्लुक् प्रसङ्गे आम् वस्तुतः ष्टिपः तु प्रयोजनम् अस्ति साक्षादेव अस्ति ष्टिपाशपानुबन्धेन निर्दिष्टं यद्गणेन च अ, यत्रैकाज्ग्रहणं पञ्चैतानि न यङ्लुकी इति वदन्ति नाम ष्टिपान् पुरस्सरं यत् कार्यमुक्तं तत्तु यङ्लुक् प्रकरणे न भवति इति परन्तु इका धातु निर्देशे प्रयोजनं वस्तुतः चिन्तनीयं द्रष्टव्यम् एतद्वार्तिकं भाष्ये अत्र पठितमस्ति पश्यतु रोगाख्यायां नुल् बहुलम् एतस्य सूत्रस्य भाष्यं भवति तत्र इदं वार्तिकं पठितम् इक्ष्तिपौ धातु निर्देशे इति तत्र कथयति इक्ष्तिपौ प्रत्ययौ धातु निर्देशे वक्तव्यौ पचेर्ब्रूहि पचतेर्ब्रूहि इति अस्ति नाम पचेः इति अस्मिन् पचेर्ब्रूहि इत्यत्र पचेः इति इका निर्देशः कृतः पचतेर्ब्रूहि इति पचतेः इति ष्टिपा निर्देशः कृतः अस्ति तर्हि तत्र कैयटः कथयति बहुलवचनाच्च क्वचिन्न भवति अत्र अत्र पश्यन्तु रोगाख्यायां नुल् बहुलम् एतद् बहुलम् अत्रापि अनुवर्तते कुत्र धातु निर्देशे एति वार्तिकं प्रति अपि अनुवर्तते बहुलस्य चत्वारः अर्थाः के क्वचित् प्रवृत्ति क्वचित् प्रवृत्ति क्वचित् विभाषा क्वचिदन्यदेव हम्म। अतः सर्वत्रापि इका वा ष्टिपा वा धातोः निर्देशः क्रियते इति नास्ति क्वचित् सूत्रे इका वा ष्टिपा वा धातोः निर्देशः नापि कृतः भवति यथा एकं सूत्रमस्ति किं भुवो वुग्लुङ्लिटोः भुवः तत्र भुवः इत्यस्य इकापि निर्देशः न कृतः अस्ति ष्टिपापि निर्देशः न कृतः अस्ति भू इति प्रकृतेः अनुकरणं विधाय भू एतस्यैव ऊकारान्तपरतया तत्र
भुवः इति षष्ठ्यन्तं प्रयुक्तमस्ति। अतः क्वचिन्न नाम क्वचित् नापि भवति। स्तिपः शितकरणात् अकर्तृवाचिन्यपि तस्मिन् शवादयो भवन्ति। यगपि क्वचित् भवति यथा विभाषा लीयते इति। यक् यक् य प्रत्ययस्तु एतत्तु स्तिबन्तानां सिद्धिक्रमः। अत्र हि लीलोर् लील् ली लीङोः यका स्तिपिनिर्देशः कृतः। स्यनि तु लीङः एव ग्रहणं स्यात्, न तु लिनातेः। तर्हि कैयटेनापि अत्र इका निर्देशचर्चा न कृता अस्ति। नागेशं पश्यामः। इक्स्तिपौ क्वचिन्नेति भुवो वुगित्यादौ शितकर्णादिति शितकर्णस्य पिबाद्या एतदपि स्तिपः विषये चर्चा चलति। पिबाद्यादेशविधानेन चरितार्थ्यादिदं चिन्त्यमस्ति। तस्मान् निर्देशेनैव विकरणप्रत्ययः विकरणः विकरणः साधनीयः। भाष्ये पचेरिति कर्मणः शेषत्वविवक्षया षष्ठी नाम एतत् अस्तु प्रयोगचर्चा अस्ति। धातुत्वर्थनिर्देशेऽप्येतौ बाहुलकात् अत एव इक्षतेः न अशब्दम् आहौ प्रभूतादिभ्यः गच्छतौ प्रदारादिभ्यः इत्यादि प्रयोगाः सङ्गच्छन्ते। अस्तु तर्हि एताभ्यां द्वाभ्याम् अपि महानुभावाभ्याम् इकः प्रयोजनं तु न उक्तम्। इदानीम् अहम् एकां व्याख्यां दर्शयामि तत्त्वबोधिनी। इतः किमपि लभ्यते वा पश्यामः। कौमुदी भवति एषा। अत्रापि एतत् पठितं किम् इक्ष्तिपौ धातुनिर्देशे पचतिः पचिः पचतिः इति तावदेव उक्तम्। अग्रे आगच्छन्तु व्याख्यां पश्यन्तु। अत्र पश्यन्तु धात्वर्थनिर्देशनम् इक्ष्तिपौ इक्ष्तिपौ धातुनिर्देशन न तत्तु अग्रे अस्ति अत्र पश्यन्तु इक्ष्तिपौ धातोर्निर्देशः अनुकरणं बहुलम् इति अनुवृत्तेः क्वचिन्न नाम अत्र न तत्तु उक्तं। पचिरिति उपसर्गात् सुनोति सुभति ध्यायते सम्प्रसारणं च इत्यादि निर्देशात् कर्तृवाचिन्यपि सार्वधातुके परे शवादयः एवं भावकर्मवाचिन्यपि सार्वधातुके क्वचिद्यक् विभाषा लीयते है इति यथा तथा हि ली लीङ् और यगा निर्देशो न तु शनेत्युक्तं यत्तु प्राचास्तिपः शित्स्करणसामर्थ्यात् शवादेत्युक्तं तन्न विभूतिर्गलायतिरित्यादि विवाद्यादेशः आवृत्ति आत्मनिवृत्त्या च शित्वस्य जातः वर्णा न अत्रापि इका निर्देशचर्चा न कृता अस्ति। एतत् मया प्रसिद्धग्रन्थत्रयं महाभाष्यम् उद्योतः अपि च तत्त्वबोधिनी बालमनोरमायाम् एतत् सूत्रं व्याख्यातम् इति मया नावलोक्यते दृष्टम्। इदानीम् अहमत्र लघुशब्देन्दुशेखरग्रन्थं द्रष्टुम् इच्छामि। तद् अष्टाध्यायी.com मध्ये तावता इतोपि अस्माभिः नारोपितम् अस्ति तथापि एकवारम् अहं मम स्थूलपुस्तकं द्रष्टुम् इच्छामि। क्षणमेकम्। यत इका धातोः निर्देशे साक्षात् प्रयोजनं मम उपस्थितं नास्ति अतः किञ्चित् तद् दृष्ट्वा वक्तव्यं स्यात्। अन्ततः अहं स्वबुद्ध्यानुसारम् अत्र एकं सिद्धान्तं वक्ष्यामि नाम निर्णय। क्षणमेकं किं सूत्रमस्ति रोगाख्यायां बहुलम् इति खलु। क्षणमेकं तिष्ठन्तु यररा रु रु अरे ये तो फिर ये अणादि सूत्र है हमें तो अष्टाध्यायी के चाहिए ना। हाँ यर यर पुस्तकेषु सूत्रान्वेषणं कियत् कालसाध्यं खलु। सङ्गणके तु अनुक्षणं कुर्मः टकटका टकटका टक यर यर रोगाख्यायां हाँ 565 शेखर ग्रन्थः एकवारं द्रष्टव्यः। यदि तत्रापि न स्यात् तर्हि अहं वदिष्यामि अत्र किम् अस्ति तर्हि जयकृष्णसिद्धान्तः श्रोतव्यः। रोगाख्यायां रोग 565 565 शेखरकारेण एतत् प्रायः अन्वाख्यातमस्ति वा द्रष्टव्यम्। धातोर् इको
धात्वर्थने रोगाख्यानं बहुलं अन्तर्धान्तरधिकन्तरदेश मत्वर्थीय शेखरः नास्ति। शेखरे एतत् सूत्रमेव न व्याख्यातं दृश्यते। अस्तु, तर्हि एकं कार्यम् इतोपि कर्तुं शक्नुमः। काशिका व्याख्यानं दृष्टं, काशिकाया मूले तु काशिकायाम् इका निर्देशस्य प्रयोजनं न, उदाहरणं तु उक्तं, प्रयोजनं न उक्तं। यथा ष्टिपः प्रयोजनमस्ति खलु, तद्वत् नोक्तम्। अकारलोपन्तरेण जातिभ्यः आदिः। अस्तु अस्तु अस्तु, इदानीं न्यासे एकवारं पश्यामः। काशिकायां कुत्र अस्ति? इक् ष्टिपौ धातुनिर्देशः अत्र अस्ति खलु। हा, अत्र पश्यन्तु, इक्स् ष्टिपौ धातु इत्येवं सङ्कृतं प्रत्सर्दिका प्रवाहिका वहे तिनि, अत्र वहे तिनि युचि अस्तु। शिरोऽस्ति अर्धहिंसायां गतो याचने गतो इक्ष्टिपौ इति। हा, ककारः कित्कार्यार्थः? हा, एकक्षणम् एकक्षणम् एकक्षणं, ककारः कित्कार्यार्थः। अस्तु अस्तु, तेन पचतिरिति सार्वधातुकनिबन्धनः शब्दः भवति। ककारः कित्कारः पचतिरिति, परन्तु ककारः तु न, इक् इति नाम कित् तु इक् अस्ति खलु, स्टिप् नास्ति खलु। पश्यामः, ककारः कित् कार्यार्थः। हा, कित् कार्यार्थः नाम तत्र गुणस्य बाधः भवति तावदेव। यथा संज्ञायां भृजिधारिसहितपि दमः, तपि दम, यथा इगुपदः कश्चन धातुः यदि भवेत्, लघुपदः कश्चन धातुः यदि भवेत्, तर्हि कित्त्वसामर्थ्यात् तस्य गुणः न भवति इति भावः। हा, यथा एतत् तत्र पश्य, यथा क्षम्यतां महोदय, तत्र तु महोदय स्टिप अपि महोदय पित्तकारणात् तत्र गुण भवेत् न महोदय? न न, एतत् न पश्यतु, न महोदय। एकक्षणं वदामि। सूत्रमस्ति खलु, त्रिषि त्रिषि मृषि कृषेः काश्यपस्य, त्रिषि इति अस्ति खलु, त्रिषि इका निर्दिष्टः अस्ति धातुः। तर्हि इक् इत्यत्र कित्करणसामर्थ्यात् पुगन्तलघुपदस्य चैतन्येन गुणः न भवति, अन्यथा तर्षि इति स्यात्, एवं खलु। अतः कित् कार्यार्थः। एकक्षणम्, अग्रे पश्यामः। तेन पचति इति न तद्वाचने तत्सम्भवः नास्ति। अग्रे गच्छामः। मञ्जरी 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 मञ्जरी, अत्र पश्यन्तु, इक्ष्टिपौ धातुनिर्देशे इति एतद् पदमञ्जरी एव अस्ति। हा, बहुवचनानुक्वचिन्न कुटिचु स्थिपः शितकरणसामर्थ्यान् क्वचिदेकविभक्तिः। एतत्तु तत्त्वबोधिनी, तत्त्वबोधिन्यामपि आसीत्। किं सिद्धति? हा, किं ककारः इत्यादि नैव। हा, अस्य ककारस्य हम्म अस्तु। एवञ्च विशेषेण यदि यथा स्टिप्पवत् प्रयोजनम् अस्ति खलु, स्टिपाशपानुबन्धेन निर्दिष्टं यद्गणेन च इति कुत्र अस्ति? ततः किमपि क्लू लभ्येत वा? स्टिपाशपानुबन्धेन निर्दिष्टं यद्गणेन च एकाच उपदेशेन दत्तात् इति स्मरामि अहम्। एकाच उपदेशेन आं दत्तात् महोदय, अत्र महोदय कौमुद्यां तत्र तत्र परिभाषा अपि अस्ति न महोदय? परिभाषा शब्देन्दुशेखरे। का वदतु। महोदय तत्र परिभाषा अपि अस्ति महोदय, तत्र विस्तृतरूपेण हा, एषा परिभाषा एव नागेश। अस्ति, सत्यं सत्यं आम् सत्यं आम् सत्यं। आम् आम् आम्, तत्र महोदय नागेश पिपाशपानुबन्धेन विस्तृतरूपेण चर्चिता। निर्दिष्टं यद्गणेन च पञ्चैतानि। परन्तु तत्र इकः चर्चा तु नास्ति खलु। नास्ति न महोदय, तदर्थमेव मया पृष्टं महोदय। तदेव अन्ततः अहं सिद्धान्तं प्रति आगच्छामि। इदानीं सूत्रकारेण धातूनां निर्देशाः त्रिभिः प्रकारैः क्रियन्ते। वदामि वा?
अत्रैव पश्यतु। एकं तु सः णुल् प्रत्ययेन धातूनां निर्देशं करोति। धात्वर्थनिर्देशेण णुल् वक्तव्यः। आशिका शायिका। इक् प्रत्ययेन निर्देशं करोति, ष्टिप् प्रत्ययेन निर्देशं करोति। कति जाताः? त्रयः जाताः। एकं द्वे त्रीणि, त्रयः जाताः। क्वचित् एतत् त्रयमपि न प्रयुङ्क्ते। णुलमपि न प्रयुङ्क्ते, इकमपि न प्रयुङ्क्ते, ष्टिपमपि न प्रयुङ्क्ते। यथा धातुः अस्ति तथैव तस्य पाठं करोति। यथा मया अधुनैव उक्तं खलु, भुवो बुग्लुङ् लिटो भुवः। तत्र न इक् अस्ति, न ष्टिप् अस्ति, न च णुल् अस्ति, णुल् अपि नास्ति। एवं खलु। तर्हि इदानीं ष्टिपः तु साक्षात् प्रयोजनमुक्तं, परिभाषा एव अस्ति, ष्टिपाशपानुबन्धेन निर्दिष्टं यद्गणेन च यत्रैकादिग्रहणं पञ्चैतानि नयङ्लुकि इति। परन्तु इकः निर्देशार्थम् एकक्षणं, मदीयम् एतद् कथनात् पूर्वम् एकवारं तत्रैव काचित् अन्या परिभाषा तु नास्ति। पाशपानुबन्धेन निर्दिष्टम्। अच्छा, अन्ते महोदय, अन्ते। हा, अन्तिमा एव अस्ति, एवं खलु। आमाम्। आम्। अत्र पश्य। आम् अत्र। तर्हि अत्र अन्यविधपरिभाषा तु नास्ति खलु कापि। स्थिपाशपानुबन्धेन निर्दिष्टम् पदगौरवाद्योग विभागो गरियान। अस्तु, अर्धमात्र अस्तु। औपदेशिक प्रायोगिक औपदेशिकयोः एव ग्रहण औपदेशिक प्रायोगिकयोः औपदेशिकस्य एव ग्रहणम्। अत्र किमपि स्यात् वा? दादेर्धातोः दादेः इकानिर्देशः अस्ति इत्यत्र औपदेशिकधातोरेव ग्रहणमिति तन्न तयोर्निर्मलत्वा भाष्या व्यवहृत्वा च निर्विवृतिं गृह्णाति ग्रहीज इति सूत्रस्थभाष्येण आद्या आद्याय अस्ति अस्तिरस्काराच्च निसमुपविभवः इत्यादौ सूत्रप्रयोगः। व्याकरणे सर्वेषु रूपमाश्रयेतरूपम् औपदेशिकप्रायोगिकयोः औपदेशिकस्यैव ग्रहणं। नाम औपदेशिकः यः धातुः अस्ति, प्रायोगिकः च यः धातुः अस्ति, तयोर्मध्ये औपदेशिकस्यैव ग्रहणं भवति इति। अत्रापि इकः चर्चा नास्ति खलु। अन्ते किमुक्तं? दादेः इति सूत्रे दादिपदस्य औपदेशिकत्वात् आदित्वा आदित्वत् लक्षणेति न दोषः इत्यन्यत्र विस्तरः। अत्र भिन्ना चर्चा अस्ति। हा, तर्हि सद्यः एवं भवतु अत्र महोदय। अहमत्र इतोपि किञ्चित् विशिष्य सूक्ष्मतया चिन्तनं करिष्यामि। किमपि तत्त्वं यदि स्यात् वदिष्यामि। यत् स्पष्टप्रतिपत्त्यर्थम् इकाधातोः निर्देशः क्रियते इति सद्यः भवतु। यथा उदाहरणाय किं सूत्रमासीत् तद् भवता उक्तमासीत्, संज्ञायां भृतृ वृजिधारि सहितविदमः, एवं खलु। महोदय, ग्रही वही अपि तत्रापि महोदय। ग्रही एक जयि, हा, तत्रापि। तत्रापि अस्ति खलु। हा, तत्रापि चिन्तयामि। ग्रहीज्या वै व्यधिवष्टि इत्यत्र कथयति खलु न? ग्रही इका निर्देश अस्ति, ज्या वै व्यधि इका निर्देश, वष्टि विचति वृश्चति। एतत्तु स्थिपा अस्ति, पृच्छति अपि स्थिपा अस्ति, भृजतीनाम् इत्यपि अस्ति। अत्र किमपि इका निर्देश प्रयोजनं स्यात् वा? न दत्तं महोदय। नास्ति, नास्ति। बालमनोरमायां पश्यामः। ग्रहिजा चकारेण अत्र परितस्य वैर्न अयदक्षणम् प्रस्मैपदग्रहण साहचर्यात् अयवयवयगतो इति पठितम्। सम्प्रदाने सिद्धे वैर्ग्रहण स्पष्टार्थमिति भाष्यम्। हम्म, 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 हम्म। तर्हि स्पष्टतार्थं यदि कुर्मः, वस्तुतः इदानीं यथा ग्रहधातुः अस्ति,
यद्यपि हकारान्तः, परन्तु अत्र यः अकारः भवति खलु इत्संज्ञायाम्, इत्संज्ञकः धातुपाठे ग्रह नाम अकारान्तता दृश्यते, सः अकारः नाम धातुपाठे विद्यमानः अकारः सः, तस्य इत्संज्ञाया पश्चात् लोपः भवति। अकारे ग्रहणे कृते अपि च इकारे ग्रहणे कृते मात्राभङ्गः तु न भवति, न च लाघवमस्ति न च गौरवमस्ति। ग्रहज्या वै व्यधि इति वदामः अथवा ग्रहिज्या वै व्यधि इति वदामः, उभयथा अपि लाघवं वा गौरवं वा नास्ति। हाँ, पृच्छी पृच्छति, पृच्छ हाँ, तथा चेत् प्रच्छजिं सायं, हाँ, प्रच्छी पृच्छी, प्रच्छी, यथा उदाहरणाय तत् स्वीक्रियताम्। इका निर्देशः कृतश्चेत् प्रच्छी इति वा स्यात्, स्थिपा निर्देशः कृतश्चेत् सम्प्रसारणं भवति पृच्छति इति भवति। तत्र तु लाघवगौरवमस्ति, परन्तु अस्य तु प्रयोजनमस्ति किं, तदेव परिभाषा या पठिता स्थिपाशपानुबन्धेन इति। तथापि अस्तु, सद्यः अहं वदामि स्पष्टतार्थं भवतु, विशिष्य किमपि प्रयोजनं भवति चेत् अहं सूचयिष्यामि। भवन्तः यदि, महोदय, हा, महोदय, एकं चिन्तनं मया कृतं महोदय। सूत्राणि प्रायः छन्दोवत् भवन्ति न महोदय? छन्दोबद्धानि भवन्ति सत्यं, परन्तु तत्र तदेव वदन्नस्मि अहम् अत्र। अत्र महोदय तस्य छान्दस् मर्यादा या न मर्यादा न, है कहते हा, हैं। तदेव अत्र अहं तदेव वदन्नस्मि। ग्रही इत्यत्र यदि इकारम् अपाकृत्य अकारः योजितश्चेदपि छन्दसः मर्यादा न नश्यति। कुतः? हि इत्युच्चारिते सति एकमेव स्वराक्षरं गृहीतं भवति खलु। ग्रह इति अकारान्तता गृहीता चेदपि एकमेव स्वराक्षरं भवति खलु। तर्हि छन्दोभङ्गः न भवति खलु। वै वा वदतु वय वा वदतु छन्दः तु रक्षितं भवति। व्यध वा वदतु व्यधि वा भवतु छन्दः तु रक्षितं भवति। वष्ट वा वदतु वष्टि वा वदतु छन्दः तु रक्षितं भवति खलु, कि नहीं? अनुष्टुप् छंद आपने आम् पढ़ा आम् होगा, महोदय। आम् श्लोके आम्। षष्ठम गुरु ज्ञान सर्वत्र लघु पंचमम। तो वो जो पंचम जो लघु होना चाहिए, वो इकार हो उकार हो ऋकार हो, हाँ, कुछ भी हो, अकार हो, उससे फर्क नहीं पड़ता, स्वरचा जो मर्जी हो, छंदो भंगः न भवेत्। अतः अकारे अकारान्ततया निर्देशे सत्यपि छन्दोभङ्गापत्तिः नास्ति। अतः तत् यः विषयः भवतः छन्दोभङ्गविषये उच्यते तस्मिन् समाधाने अपि तावत् बलं नास्ति। सद्यः एतावदेव भवतु, नाम मुखसुखार्थम् अथवा स्पष्टतार्थम् इति भवतु। विशेषेण किमपि प्रयोजनं मम दृग्गोचरं स्यात् अहम् अवश्यं तत्र व्यवहरिष्यामि भवद्भिः सह। परन्तु अस्तु। स्टिपः, स्टिपानिर्देशे यथा प्रसिद्धं प्रयोजनमस्ति खलु स्टिपाशपानुबन्धेन, तथा इका प्रयोजने, इका निर्देशने प्रयोजनं तथा प्रबलं प्रयोजनं न श्रुतं। श्रुतं स्यादपि चेत् मम सद्यः स्मरणे नास्ति, अहं तद् विचिन्त्य वदिष्यामि। परन्तु यदि तावत् प्रसिद्धं प्रयोजनं यदि अभविष्यत्, यथा स्टिपा निर्देशे प्रयोजनं भवति, तर्हि तु तद् अनायासमेव स्मरणे आगच्छति स्म। ल लघुः, लघु वा प्रयोजनं किमपि स्यात्, परन्तु यदि स्यात् अहम् अवश्यम् आलोच्य, अहं न जानामि चेत् मम गुरून् पृष्ट्वा वा वदिष्यामि, अथवा स्वयं स्वाध्यायबलेन वा दृष्ट्वा सूचयिष्यामि। अस्तु। अस्तु महोदय, धन्यवादः। अग्रे भवता उक्तम् इक् प्रत्ययेन सह निर्दिष्टाः धातवः उणादिसूत्रेषु अपि दृश्यन्ते, दृश्यन्ते दृश्यन्ते, सत्यम्। अग्रे गच्छामः। उणादिर्वाणां क्रमः, उणादिसूत्राणां क्रमः कं सिद्धान्तं पुरस्कृत्य विरचितः? यथा धातुपाठः अन्तिमम् अक्षरं पदं च मनसि निधाय विरचितः। अथवा किमपि विशिष्टं प्रयोजनम्। धातुपाठः अन्तिमम् अक्षरं पदं च निधाय निर्विरचितः नाम अत्र कः अभिप्रायः भवतः? महोदय, महोदय एवम् अस्ति न महोदय, यदा प्रथमधातुः अस्ति भू, हम्म, तद् हम्म, अग्रे महोदय ये सप्तविंश धातवः सन्ति, हम्म। ये धकारान्त अन्तिमं वर्णं महोदय ध अस्ति, वर्गीय अन्तिमं वर्णं। पुनश्च ते सर्वे आत्मनेपदिनः सन्ति। न, तत्र तथा तथा अग्रे महोदय तकारान्त अस्ति। नैव, भू एवं महोदय, न, एवं। भू एतद्धा भू धातोः अनन्तरम् एतद्धातुः अस्ति खलु। एदग्रे महोदय धकारान्त सर्वे अस्ति महोदय। न, तत् सत्यं, परन्तु भवता उक्तं खलु पुनः अत्र। पुनः ते सर्वे आत्मनेपदी पदिनः अपि तत्, सन्ति। हा हा हा, तत् सत्यं। तदग्रे तथा अग्रे महोदय तकारान्त।
हम्म। एवं एवं महोदय, तदर्थं मया पृष्टं महोदय, उणादिसूत्रेषु अपि काचित् व्यवस्था अस्ति वा न वा महोदय? तथा इदानीम् उण् प्रत्ययः प्रथमः उक्तः अस्ति। उण् तु अस्ति महोदय, उण् आदि यस्य सा तत्तु हम्म। न सत्यं महोदय। उण् एतदनन्तरम् अन्यः प्रत्ययः कः उक्तः? तदेव तो महोदय विस्तृतरूपेण न दृष्टं महोदय। हा, अपि च तत्र धातुपाठे अपि सः क्रमः सर्वत्र अस्ति वा यः भवता उक्तः? प्रायः एवम् अस्ति महोदय, यतोहि हम्म। प्रयोजनं किमपि विशिष्टं न भवितुम् अर्हति, किन्तु एवम् एवम् अस्ति मन्ये महोदय। तथा परन्तु तथा एकत्रैव इति नास्ति। धकारान्तः अग्रेपि बहवः सन्ति। अपि च प्रथमः भू इति अस्ति, तर्हि भू एतदनन्तरम् अन्ये तु अन्ये तु उकारान्ताः न सन्ति खलु। न महोदय, धकारान्ताः भूतो सन्ति, क्रमेण सन्ति धकारान्ताः, तत् सत्यम्। हम्म। तर्हि एकवारम् अत्र पश्यतु, उणादिकोशं पश्यामः। पश्य, उण् अस्ति, उण् उण् ऊञ् अस्ति, ञुण्, हा? पुनः उ उ उ इति जातम्। प्रत्ययानां तु अनुवर्तनं भवति, परन्तु शब्दानां तथा धातूनां तथा अस्ति वा? नास्ति खलु। क्रिवापाजिमे भिन्ना भिन्ना धातवः सन्ति न वा? आं महोदय, अत्र अत्र आदौ महोदय सर्वे ये प्रत्यय सन्ति ते नकारान्त सन्ति वा महोदय? एवं वा महोदय? अणितः अणितः अणित् प्रत्ययः। नेतः। तदनन्तरं केवलम् उ इति प्रत्ययः अस्ति, पश्यतु। उ तदनन्तरं कु प्रत्ययः अस्ति, पश्यतु। तदनन्तरं चित् प्रत्ययः आगतः, उरुच्, तदनन्तरं नित्, पुनः चित्, मिश्रणम् अस्ति एव। तद् अनुवृत्तिसौकर्यार्थं प्रत्ययाः अग्रिमसूत्रे अनुवर्तन्ते, अतः समानरूपेण दृश्यन्ते, परन्तु धातवः तु अत्र धातूनां क्रमविशेषः नास्ति। क्वचिदस्ति अपि अत्र पश्यतु। इषि इत्यस्य मुदिमदि, खिदिच्छिदि, भिदिमन्दि, चन्दी, एतावत्पर्यन्तम् एते तकारान्तः दकारान्तः धातवः सन्ति। तत्र तिमि मकारान्त, मिहि हकारान्त, मुहि हकारान्त, पुनः मुचि चकारान्त, अतः अत्र तथा विशेषण क्रमः नास्ति। अस्तु। अस्तु वा महोदय? अस्तु महोदय। पश्यतु एकवारं, भवानपि पश्यतु। अग्रे भवता आम् आं महोदय। कैटभ जित् इति अत्र जि न्यूनीकरण इत्यर्थे प्रयोगः भाति, न तु जि जये। कथं कैटभ इत्यस्य का व्युत्पत्तिः उक्ता आसीत् गते अस्मिन्? महोदय भवान्, अहं मन्ये अनवधानेन भवान् उक्तं महोदय, जी जय इति। मया वा? हा हा। आम् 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 अत्र महोदय, तदर्थमेव महोदय मम मनसि प्रश्नः अस्ति, इति जी जय इति धातूनाम् अनेकार्थत्वात् इति हा, अपि अत्र प्रयोक्तुं शक्यते वा न वा महोदय? अत्र एतेन व्युत्पत्तिः उक्ता अस्ति, अत्र पश्यतु, कैटभम् अजैषीत्। सम्यक्। इदानीं तत्र भवान् जी धातुम् एकवारं परिशीलयामः, अधुनैव ज्ञायते। आम् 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 महोदय, तत् महोदय अष्टाध्यायी कौमुदी मध्ये स्पष्टरूपेण लिखितं महोदय, तदर्थं मया पृष्टम्। कुत्र लिखितं तत्र? जी जी, हाँ, उद्घाटयतु महोदय। हाँ, अभिभवे। अत्र हा पश्यतु, हा हाँ, अत्र पश्यतु महोदय। अत्र हा महोदय यदा अस्मिन् हा, भवतः शब्दः। हरि ओम्। जी हा हा, वदतु। भवतः शब्दः अत्र पठतु। हा हा महोदय, न श्रूयते। महोदय धातुम् उद्घाटयतु, जी अभिभवे। हा, अत्र जय महोदय जय। यः एक्स्क्लमेटरी मार्क् अस्ति न महोदय उपरि, हाँ तस्य पूर्वं महोदय, भवादिपूर्वम्, अत्र हाँ पश्यतु, अत्र महोदय महोदय पश्यतु। हाँ, सम्यक् सम्यक्, तर्हि मम अनवधानं भवितुमर्हति। अतः एतं धातुं वा स्वीकुर्मः, एतं धातुं स्वीकुर्मः। कं? जी अभिभवे, अभिभवार्थकः। अभिभवाः नाम पराजयः।
सम्यक्, तत् परिष्कुर्वन्तु। उत्तमम्। अस्तु महोदय, धन्यवादः महोदय। हा हा। तदेव। तर्हि अस्तु, इका धातूनां निर्देशे अहम् एकवारं चिन्तनं कृत्वा वदिष्यामि। अन्यः कोऽपि प्रश्नः अद्यतनपाठसन्दर्भे अस्ति चेत् वदन्तु, अन्यथा अग्रिमं श्लोकं वयम् अग्रिमकक्षायां पठिष्यामः। अस्तु। यस्य ज्ञानदया सिन्धोरगाधस्यानघा गुणाः सेव्यतामक्षयो धीरा सश्रियचामृताय च। एवञ्च तत्र अमरकोशः इत्याख्यस्य ग्रन्थस्य प्रथमकाण्डस्य स्वर्गवर्गस्य एषः अस्माकं क्रमे द्वाविंशः पाठः सम्पन्नः भवति। अग्रिमं श्लोकमादाय अग्रिमे पाठे उपस्थिताः भविष्यामः। पुनः रामजन्म रामजन्मोत्सव शुभकामनापूर्वकं सर्वेभ्यः नमस्कारः।